द्वादश स्कंदः अतः प्रथमोऽध्यायः फर्स्ट चैप्टर फ्रॉम श्लोका 21 कान्वायनायि मे भूमिं चत्वारिंशच्च पञ्च च शतानि त्रीणि भोक्ष्यन्ते वर्षाणां च कलौ युगे हत्वा कान्वं तु शर्माणं तद्भृत्यो वृषलो बली गां भोक्ष्यति अन्ध्रजातीयः कञ्चित्कालमसत्तमः कृष्णनामात तद्भ्राता भविता पृथिवीपतिः श्रीशान्तकर्णस्तत्पुत्रः पौर्णमासस्तु तत्सुतः लंबोदरस्तु तत्पुत्रः तस्मात् शिबिलको नृपः मेघस्वातिः चिबिलकात् हठमानस्तु तस्य च अनिष्टकर्मा आलेयः तलकस्तस्य चात्मजः पुरीशबीरुः तत्पुत्रः ततो राजा सुनन्दनः शकोरो बहवो यत्र शिवस्वातिररिन्दमः तस्यापि गोमती पुत्रः पुरीमान् भविता ततः
मेदशिरा शिवस्कन्दः यज्ञश्रीः तत्सुतस्ततः विजयः तत्सुतो भाव्यः चन्द्रविज्ञः सलोमदिः एते त्रिंशन् नृपतयः चत्वार्यब्दशतानि च षट्पञ्चाशच्च पृथिवी भोक्ष्यन्ति कुरु नन्दन सप्ताभीरा आवभृत्या दशगर्दभिनो नृपाः शङ्का षोडश भूपाला भविष्यन्ति अतिलोलुपाः ततोष्टौ यवना भाव्याः चतुर्दश तुरुष्ककाः भूयो दश गुरुण्डाश्च मौना एकादशैव तु एते भोक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवाधिकांश नवतिं मौना एकादशक्षितिम् भोक्ष्यन्ति अब्दशतान्यङ्गत्रीणि तैः संस्थिते ततः किलिकिलायां नृपतयो भूतनन्दोऽथ वङ्गिरिः शिशुनन्दिश्च तद्भ्राता यशो नन्दिः प्रवीरकः
इत्येते वै वर्षशतं भविष्यन्ति अधिकानि षट्। तेषां त्रयोदश सुता भवितारश्च बाह्लिकाः। पुष्पमित्रोतराजन्यो दुर्मित्रोऽस्य तथैव च। एककाला इमे भूपाः सप्तान्ध्रा सप्तकोसलाः। विदूरपतयो भाव्या निषदास्तत एव हि। मागधानां तु भविता विश्वस्फूर्जिः पुरञ्जयः। करिष्यत्यपरो वर्णान् पुलिन्दयदुमुद्रकान्। प्रजाश्च ब्रह्मभूयिष्ठाः स्थापयिष्यति दुर्मतिः। वीर्यवान् क्षत्रमुत्साद्य पद्मवत्यां स वै पुरी। अनुगङ्गामाप्रयागं गुप्तां भोक्ष्यति मेदिनी। सौराष्ट्रावन्द्या भीराश्च शूरा अर्बुदमालवाः। रात्या द्विजा भविष्यन्ति शूद्रप्राया जनाधिपाः। सिन्धोस्तटं चन्द्रभागां कौन्तीं काश्मीरमण्डलम्।
भोक्ष्यन्ति शूद्राव्रात्याद्या म्लेच्छश्च ब्रह्मवर्चसः भोक्ष्यन्ति शूद्राव्रात्याद्या म्लेच्छाश्च ब्रह्मवर्चसः तुल्यकाला इमे राजन्मे क्षप्रायाश्च भूभृतः एते अधर्माणृतपराः फल्गुदास्तीव्रमण्यवः स्त्रीबालगोद्विजग्नाश्च परदारधनादृताः उदितास्तमितः प्रायाल्पसत्त्वाल्पकायुषः असंस्कृता क्रियाहीना रजसा तमसावृताः प्रजास्ते भक्षयिष्यन्ति म्लेच्छा राजन्यरूपिणः तन्नाथास्ते जनपदाः तच्छीलाचारवादिनः अन्योन्यतो राजभिश्च क्षयं यास्यन्ति पीडिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे प्रथमोऽध्यायः।